सर्वेपि मंगलमुद्रां स्थापयन्तु आयन्तु वयं प्रभुस्मरणं कुर्मः। नमो अरिहन्ताणं नमो सिद्धाणं नमो आयर्याणं नमो वज्रायाणं नमो लोये सौवसाहुणम् इंदसद्वन्द्याणं तिहुवणहिदमधुरविशदवक्काणम् अन्तातीतगुणाणं नमो जिणाणं जिदभवाणं। पंच परमेष्टि भगवान की जय। देवादिदेव श्री 1008 ऋषभ देव भगवान की जय। परम पूज्य आचार्य प्रवर श्री विद्यासागर जी महाराज की जय। परम पूज्य आचार्य गुरुवर श्री समय सागर जी महाराज की जय। द्वादशांग जिनवाणी माता की जय। आचार्य गुरुवरः दोहा छन्दसि लिखितवान्। एकं दोहा छन्दं पठामि, अनन्तरं इदम् अधिकं नास्ति, अनन्तरं वयं संस्कृतेपि गमिष्यामः। आचार्यः लिखन्ति विषय विषम विष है सुनो, विष सेवन से मौत, विषय कषाय विसार दो, स्वानुभूति सुख स्रोत। विषयः अर्थात इंद्रिय विषयः विषवत वर्तते। विषः अर्थात गरलम है ना, जहर। विषयः विष इव अस्ति, अतः अस्माभिः विषय सेवनं न करणीयम्। आचार्यः वदन्ति विषयं कषायं च त्यजन्तु, तदानीं सुखस्य स्रोतः समक्षम् आगमिष्यति। अर्थात आत्म साधनायाम एव सुखोत्पत्तिः भवति। वास्तविकं सुखम अध्यात्मं वर्तते, आत्माधीनं वर्तते। अस्तु, इदानीं संस्कृत कक्षां पठामः। विगत कक्षायां मान्याः वयं भूतकालिक क्रियापदानां प्रयोगं किञ्चित् ज्ञातवन्तः। अभ्यासं लेखनं तत् अहं यद्यपि न दत्तवान्, अहं तु केवलं भाषणाय तत्र प्रेरितवान्। तत् ऑडियो रिकॉर्ड कृत्वा प्रेषणीयमासीत्, परन्तु केचन जनाः तत् लिखित्वा प्रेषितवन्तः। नास्ति चिन्ता, नववाक्यानि ते लिखित्वा प्रेषितवन्तः, तेषां स्वागतम् अस्ति। अहं तेषां प्रशंसां करोमि यत् ते गृहकार्यं सम्यक् रीत्या सम्पादयन्ति। इदानीम् अग्रे वयं चलामः। मन्येऽहम् इदानीम् एकस्य अभ्यासस्य एवं प्रयोगः न करणीयम्। इदानीम् अस्माकं स्तरः किञ्चित् अधिकं भवेत्, इतोपि अग्रे वयं चलामः। अस्तु, अतः एकः अपि जनः एकस्य अभ्यासस्य पूर्तिं कर्तुं शक्नोति, शीघ्रं शीघ्रं सः वक्तुं शक्नोति। एवं वयं करिष्यामः। अस्तु, अनन्तरं संवादमपि स्थापयामः। संवादं कुर्मः। पुनः किं नाम तस्य गीतमपि गास्यामः। आगच्छन्तु, अथवा कथाश्रवणं, महापुरुष चरित्रश्रवणम् इत्यादिकं किमपि साधयामः। अत्र मिश्रित अभ्यासः अस्ति। एकवारं कोऽपि अथवा कापि रूपाणि श्रावयति वा भूतकालिकक्रियायाः? हिंदीयां वदामि, कोई भी आप में से भूतकाल के क्रियापद के रूप सुनाएंगे? जी भैया जी, मैं सुनाऊं परिधि? हाँ, परिधि महोदया वदतु। महोदय भवती वदतु। अपठत्, अपठताम्, अपठन्, अपठ, अपठतम्, अपठत्, अपठम्, अपठाम्, अपठाव, अपठाम्। शोभनम्। एकं वाक्यं स्मरन्तु। संस्कृतभाषायां शब्दरूपाणि धातुरूपाणि च आधारभूतानि सन्ति। यदि वयं शब्दरूपाणि धातुरूपाणि च न जानीमः अथवा न स्मरामः चेत् अस्माकं गतिः भवितुं न शक्नोति। एतत् पादद्वयम् अस्ति संस्कृतभाषायाः
संस्कृतशरीरस्य पादद्वयं किमस्ति शब्दरूपाणि धातुरूपाणि च। अनन्तरं व्याकरणं पठिष्यन्ति चेत् तद् भिन्ना कथा भविष्यति, परन्तु आरम्भिकस्तरे तु एतेषां स्मरणं बहु अनिवार्यम् अस्ति। अतः सर्वे जनाः अत्र निवेद्यन्ते, अथवा सर्वान् जनान् अहं निवेदयामि यत् कृपया एतेषां स्मरणम् अवश्यं कुर्वन्तु। लोट् लकारे श्रावयन्ति वा कोऽपि? जी भैया जी, जी भैया जी। अनीता महोदया। पठतु, पठताम, पठन्तु, पठ, पठतम, पठत, पठानि, पठाव, पठाम। शोभनं, पठानि पठाव पठाम। एवमेव वर्तमानकाले कः वदिष्यति लट् लकारे? हम बताएंगे। कविता महोदया वदति वा पठति इत्यादिकम्? हाँ ठीक है भैया, जय जनेन्द्र। पठति, पठति, पठतः, पठन्ति, पठसि, पठत, पठत, पठामि, पठाव, पठाम। एतत् पूर्वाभ्यासः अस्ति, अतः एवं जी भैया जी। वो भी याद पठति, करेंगे भैया। पठतः, पठन्ति, पठसि, पठथः, पठथ, पठामि, पठावः, पठामः। उत्तम पुरुषे भवति वदति पठामि, पठाव, पठाम। एवं वदामः चेत् लोट् लकार रूपाणि भवन्ति। तत्र पठानि, पठाव, पठाम एवं भवति। अतः विसर्गयोजनं करणीयम्। अस्तु, अत्र मिश्रित अभ्यासः अस्ति। अहं पञ्चवाक्यानि वदामि, अनन्तरम् एकः जनः सर्वाणि वाक्यानि वदिष्यति। पश्यन्तु। ते छात्राः पुस्तकम् अपठन्, वयं पत्रम् अलिखाम, तौ कुत्र अगच्छतम्, क्षम्यताम्, अगच्छताम्, सिंहाः अगर्जन्, मयूराः अनृत्यन्। सरलमस्ति। कः वदिष्यति? जी मैं बोलती हूँ। अभिलाषा महोदय वदतु। जी। वानरः अखादन्, मेघः अवर्षन्, अध्यापकः पाठान् अपाठयन्, यूयं लेखनीः अयच्छत्, आरक्षको चोरम् अताडयताम्, आवां अक्रीडाव। एकं निवेदनं मध्ये अहं वदामि, क्षम्यताम्। अन्ये जनाः कृपया ध्यानेन शृण्वन्तु। यदि अभिलाषा महोदया कुत्रापि अशुद्धं वदति तर्हि अहं प्रक्ष्यामि अनन्तरम्। इदानीं मध्ये मा वदन्तु, अन्ते वदन्तु अभिलाषा महोदया कुत्र अशुद्धिं कृतवती। वदतु। आवाम् अक्रीडाव, युवां पुस्तकम् अलिखतम्, अहं शिलाखण्डम् अक्षिपम्, ते श्लोकान् अवदन्, युवां शाकम् अकर्तयतम्, सा गीतम् अगायत्, पुष्पाणि अशुष्यन्। भैया जी दो जगह गलती है इनकी, युवाम में। द्वाविंशति और पंचविंशति। एवं द्वादशे किं भवेत्? आवाम पुस्तकम् अलिखत्। युवाम् अस्ति, युवाम्। युवाम अलिखतम ही आएगा। अलिखतम सा उक्तवती, भवती वदति अलिखत। वस्तुतः अत्र द्विवचनम् अस्ति, यूयम् इति नास्ति। अस्तु, पुनः अन्यत्र कुत्र उक्तवती अनिता महोदय? पंचविंशति, पंचदश मध्ये युवां शाकम् अकर्तयतम्। तदेव यही बोला था। सा तदेव उक्तवती। अस्तु, तस्याः त्रुटिः नास्ति, सा सम्यक् रीत्या उक्तवती। मुझे सुनने में थोड़ी गलती कदाचित् एवं भवति, श्रवणदोषोऽपि भवति एव। भाई साहब 12 नंबर का फिर से बता दीजिए, 12 नंबर का। युवां पुस्तकम् अलिखतम्।
जी जी ठीक लिखा था मैंने, ठीक। मित्राणि क्षम्यतां मित्राणि इति वदामि। मान्याः पश्यन्तु, एषा महोदया सम्यक् रीत्या सर्वम् उक्तवती। सर्वे करताडनं कुर्वन्तु, एवं तत्र कर्तुं शक्नुवन्ति। अस्तु, करताडनम्। अग्रे चलामः। अत्रापि त्रिषु पुरुषेषु भूतकाले द्विवचनाभ्यासः अस्ति। द्विवचने अत्र अस्ति। यथा अहं वदामि तौ कथां, भूतकाले वक्तव्यं चेत् तौ कथाम् आलिखताम्, ते बालिके आगच्छताम्, अगच्छा आवाम् अङ्कनीम् अयच्छाव, युवां मोदकानि अखादतम्, बालौ दुग्धम् अपिबतम्, अपिबताम्, अपिबताम्। अस्तु, एवं वाक्यानि वक्तव्यानि। कः वदिष्यति? अभिलाषा महोदयाम् अतिरिच्य अन्यत् जनः कोऽपि? अहं वदामि मैं बोल के देखूं भाई साहब? विजया महोदया वदति। जी। आवाम आम्रफलम अपश्यताम, अपश्यन्, युवाम छात्रम अबोधयत्। ठीक भाई साहब? भवती वदतु, वयम् अन्ते वदिष्यामः। धनिकौ धनम गणयन् अगणयत्, तौ वस्तूनि अनयताम, बालिके उद्याने अक्रीडिताम। अस्तु, पञ्चवाक्यानि महोदया उक्तवती। इदानीम् एषा त्रुटिं कृतवती वा? कृतवती। कृतवती। कः वदिष्यति त्रुटिं? महोदया वदति, आदरणीया प्रभा महोदया वदति। आवाम् आम्रफलम् अपश्याव। आम्, महोदया अपश्यत् इति किञ्चित् उक्तवती। एवम्, अपश्याव, उत्तमपुरुषे द्विवचनम् अपश्याव, अपठाव, तथा भवेत्। अन्यदपि? युवां छात्रम् अबोधयतम्। आम्, अबोधयतम्, तत् अबोधयत् इति एव सा उक्तवती प्रायः। अग्रे? धनिकौ धनम् अगणयताम्। अगणयताम्, एवम्, अपठत् अपठताम्, अगणयत् अगणयताम्। शोभनम्। नवमवाक्यं तु सा सम्यक् वक्तवती। तौ वस्तूनि अनयताम्। सम्यक्। एवम्। अस्तु, भवती शनैः शनैः आगमिष्यति। गच्छतः एव स्खलनं भवति। न गच्छति चेत् स्खलनमपि न भवति। अतः अवश्यं गन्तव्यं, तदेव गतिः आगमिष्यति। अग्रे? 10 नंबर का क्या बोलना था भाई साहब? बालिके उद्याने अक्रीडिताम। क्रीडताम्, क्रीडितां न, क्रीडताम्। ठीक ठीक। अक्रीडताम्। अस्तु, 11तः 15 पर्यन्तं वदिष्यति। इतः साधना महोदया भवती वदति वा? जयतु जिनेन्द्र गुरुवर्य। आम्। कल नहीं भैया जी, नहीं जम रहा संस्कृत में। अस्तु, अस्तु। नहीं आने से नहीं समझ में आ रहा भैया जी। इदानीं पश्यतु, भवत्याः पार्श्वे पुस्तकम् आगतवती वा? आगतवत् वा? ना भैया जी, न आगतवती। इदानीम् आगतवती। आगमिष्यति। दिनद्वये दिनत्रये वा आगमिष्यति इति मम अनुमानम् अस्ति। इदानीं शीघ्रं शीघ्रं सन्देशः अपि आगच्छति। भवतः दूरवाण्यां तु सन्देशः आगच्छत् वा? ना भैया जी, मम दूरवाणी मध्ये तु आगच्छति यत् मम नाम्ना एकं पार्सल् बुक् अस्ति, तत् बेङ्गलूरु प्राप्तम्, इदानीं बरूर् प्राप्तम्, एवमेवम् आगच्छति। मुझे भी नहीं आया भैया जी। एवम् अन्येषाम्। अस्तु, आगमिष्यति। जनत्रयस्य तु पुस्तकम् आगच्छत्। 2 अथवा 3 लोगों की पुस्तक आ चुकी है। मिली भैया जी। आगमिष्यति, चिंता मास्तु। हमें भी नहीं मिली शनैः शनैः। भैया जी, हमारी भी नहीं आई। आम्, तत्र अस्माकं सर्वकारविभागः, किं नाम, डाक विभागः अस्ति। डाक इत्युक्ते किम् उच्यते? पत्रवाहन विभागः यः अस्ति, सः शनैः शनैः चलति। पुरातनविभागः अस्ति खलु,
अतः तथा भवतु। अस्तु, अन्यः कः वदिष्यति पञ्चवाक्यानि? परिधि भैया जी। आं वदतु। अन्यजनाः शृण्वन्तु, यदि महोदया त्रुटिं करोति चेत् वयं वदिष्यामः। एते महिले अजल्पताम् आवां वेद मंत्रान् अजपाव अनुजौ श्लोकम् अवदताम् मूर्खो मार्गे जनान् अनिन्दताम् बालकौ उत्तरम् अस्मरताम्। शोभनम्। एवं वाक्यानि वदन्ति। कुत्रचित् त्रुटिः अस्ति वा? नहीं ना। भैया जी, सारे सही है। एवं त्रुटिः नास्ति। महोदयायाः कृते अपि करताडनं कुर्मः। एवम्। अस्तु, शोभनं कार्यं कृतवती। एवमेव बहुवचने अपि अभ्यासः अस्ति। कृपणाः फलानि अजिघ्रन्, चोराः धनम् अनयन्, सैनिकाः शत्रून् अमारयन्, ते दुर्गुणम् अत्यजन्, एताः गीतम् अगायन्। किं त्रुटिं कृतवान् वा अहम्? नहीं सर, कोई गलती नास्ति। इदानीं कः वदिष्यति? अत्र एकं नूतनम् अस्ति वा? नथिंग 1A142 इत्यादिकं लिखितमस्ति। नथिंग कः अस्ति एषः? आप सुन पा रहे हैं मुझे? नथिंग 1A142 लिखा हुआ किसी के मोबाइल पर। नथिंग। आप इस कक्षा में आपका स्वागत है। कौन बोल रहे हैं? कृपया अपना परिचय दीजिए। अनम्यूट कर्तुमपि वदामि, परन्तु न वदति। अस्तु, हिन्दीभाषायां वदतु तस्य कृते। अहम हिंदीयाम् उक्तवान्। मैं कहना चाह रहा हूँ, हमारी सभा में एक कोई सज्जन है जिनके मोबाइल पर लिखा हुआ है नथिंग A142। अपना नाम चेक कीजिए एक बार, और आप अगर दूसरे नाम से हैं कोई, अथवा ये आईडी उसका गलत लिखी हो, हमको बता दें कौन बैठे हुए हैं, ताकि हम आपसे पूछ सकें प्रश्न इत्यादि। अस्तु, तावत् ज्योति जैन महोदय वदति। जी भैया जी, जय जिनेन्द्र। हाँ। नर्तकाः नृत्यन् नर्तकाः अनत्यन्, छात्राः विषयम् अस्मरन्, धेन्वः तृणम् अचरन्, सेविकाः पात्राणि अक्षाल्यन्, वयं कथाः अरचयन्, यूयं वस्त्राणि अधरन्, सेविकाः गृहम् अमार्जन्, वयम् आम्रफलम् अखादन्, यूयं तान् अनिन्दन्, वयं सेवकान् असूचयन्। इदानीं कः वदिष्यति? महोदया किमपि त्रुटिं कृतवती वा? 10 संख्यातः। आम्, पश्यन्तु। महोदया किं कृतवती? सर्वत्रापि प्रथमपुरुषम् एव उक्तवती। प्रथम पुरुष अच्छा भैया जी, सॉरी। मध्यमपुरुषस्य उत्तमपुरुषस्य प्रयोगं न दोबारा बोलती हूँ भैया जी, दोबारा बोल देती हूँ। न, अत्र दशमस्थाने वदतु। दशमे वयं वयं कथाः वयं कथाः अरचयाम, यूयं वस्त्राणि अधरत्, हाँ, सेवकाः गृहम् अमार्जयन्, वयम् आम्रफलम् अखादाम,
आखादाम वयम् आम्रफलम् आखादाम पुनः आखादाम यूयं तान् यूयं अनिन्दत तान् अनिन्दत एवं वयं सेवकान् सेवकान् असूच्याम। असूचयामः। अस्तु, एवमत्र अभ्यासः भवति। अत्र मिश्रिताभ्यासः पुनः अपि अस्ति अन्येषामपि। यथा वयं गायामः वर्तमानकाले भवति, भूतकाले वयम् अगायामः। तौ भैया जी क्षमस्व भैया जी। आम् भैया जी आज की और कल की परसों की जैसे जैसे कठिन अभ्यास होता है, तो अगर आप वीडियो क्लिप डाल दें तो हम रिपीट होगा तो हमको समझ में आएगा भैया जी। अहं प्रेषितवान्, केवलं गतदिवसस्य एव नास्ति, तदपि अहं प्रेषयिष्यामि, चिन्ता नास्ति, करिष्यामि, अहम् अपलोड् करिष्यामि। धन्यवाद भैया। अस्तु, अन्यत् सर्वम् अस्ति प्रायः, केवलम् एकदिनस्य एव नास्ति। अस्तु, अहं प्रेषयामि लिङ्क्, तत् भवन्तः पुनः पुनः द्रष्टुं जी शक्नुवन्ति। भैया जी लिंक भेज दीजिए कृपया। अवश्यं। तत् चैनल् यत् अस्ति स्वाध्यायान् मा प्रमद इति नाम्ना एव इदानीं तस्य नामकरणम् अस्ति। तत् भैया जी 35 38 तक दिखा, उसके बाद नहीं दिखा मुझे वा यूट्यूब अहं पे। द्रक्ष्यामि। अस्तु अस्तु, अत्र अद्य तावत्पर्यन्तं स्थापयामः, अधिकम् अभ्यासं न कुर्मः। एतत् सरलमस्ति, वर्तमानकालस्य भैया भूतकाले अद्य तु अष्टमी अस्ति, 1 घण्टा पर्यन्त चलति। एवम् एवं, मम मनसि तु सा एव चिन्ता भवति वारं वारम्। अस्तु, नास्ति चिन्ता, तदानीं चलामः, शनैः शनैः वर्धामहे। एकं गीतमपि वयं मध्ये गास्यामः। पुरातनगीतं स्मरन्ति वा? मनसा सततं स्मरणीयम्। आम्, तत् लिखितमपि आसीत् कस्याचित् पार्श्वे, महोदयः पार्श्वे। अहं प्रेषितवान् अत्र एकवारम्, अहम् इतः किं नाम उद्घाटयामि एकवारं गीतं। वयं किञ्चित् गीतं गायामः, अनन्तरं संवादं करिष्यामः। एकक्षणम्। अधिकं पठामः चेदपि मनसि भारः भवति, स्मरणे न आगच्छति, कठिनता भवति। विलासमहोदयं प्रेषितवान् अहं पूर्वं, तत्र गीतं स्यात्। आम्, अत्र अस्ति इदं गीतम्। आयान्तु, वयं गायामः। दृश्यते वा गीतं? आम आम गतं। कः गास्यति, का गास्यति वा? आम गास्यति। कः भैया नाम जी वदतु? साधना जी। साधना महोदय। अहं न गायामि, भाई भवती साहब एव थोड़ा गास्यति। सेंटर में कर दीजिए ना। भाई साहब थोड़ा व्यवस्थित नहीं दिख रहा है मुझे। एवम् एवम्, अत्र अस्य केन्द्रीकरणं भवति वा न वा? बहु कठिनम् अस्ति इदं तु, यतोहि डाउनलोड करोमि नो चेत्। एकक्षणम्। आप लोगों को सही दिख रहा है, हमारे में तो अच्छा आ रहा। अच्छा है, दिख रहा है अच्छा भैया जी। अच्छा दिख रहा है भैया जी, अच्छा दिख रहा है। दिख रहा है, अब दिख रहा है। हाँ, अस्तु अब दिख रहा है भाई साहब। साधना महोदय गायतु। जी भैया। मनसा सततं स्मरणीयं वचसा सततं वदनीयं लोकहितं मम करणीयं लोकहितं मम करणीयं न भोगभवने रमणीयं न च सुखशयने शयनीयम् अहर्निशं जागरणीयम् लोकहितं मम करणीयम् मनसा सततं स्मरणीयं लोकहितं मम करणीयम् न जातु दुःखं गणनीयं न च निज सौख्यं मननीयं कार्यक्षेत्रे स्मरणीयं लोकहितं मम करणीयम्। अस्तु अस्तु, भवती पदद्वयं गीतवती, शोभनं गीतं महोदया गीतवती। एकवारं सर्वेपि महोदयायाः कृते करताडनं कुर्वन्तु। सम्यक् रीत्या गीतवती। पश्यन्तु, एकस्मिन् दिने वयं संस्कृतस्य नाम्ना एव भयं कुर्मः स्म, यत् अहो संस्कृतं तु कठिनं भवति, कः
पठितुं शक्नोति एवं भवति अथवा पुरातनी भाषा। इदानीं वयं तस्यां भाषायां गीतमपि गायामः इति बहु अस्माकम् उपलब्धिः अस्ति। अन्यस्यै अथवा अन्यस्मै अहम् अवसरम् इदानीं कल्पयामि। कः गातुम् इच्छति? भाई साहब मैं गा के देखूं? आम्, विजया महाभागा। मैं भी विजया महोदय अनन्तरम् अन्यानपि दास्यामि अवसरं। वदतु। मनसा सततं स्मरणीयं वचसा सततं वदनीयं लोकहितं मम करणीयं लोकहितं मम करणीयं दुःखसागरे तरणीयं कष्टपर्वते चरणीयाम् विपत्तिविपिने भ्रमणीयं लोकहितं मम करणीयं मनसा सततं स्मरणीयं लोकहितं मम करणीयं गहनारण्य एकमेकं पद्यम् अन्यस्मैपि वदामि। शोभनं गीतवती, कुत्रापि दोषः नास्ति, सम्यक् रीत्या भवती गायति। उत्तमं। वयं करताडनं कुर्मः, स्वागतं कुर्मः। इदानीं कः उक्तवान्? रेवती महोदय। भवती के साथ क्या बोलेंगे? आपने बहुत अच्छा गाया। भवती गीतवतु। आम्, स्त्रीलिंगे गीतवती, पुल्लिंगे गीतवान्। गीतवती। इदानीं रेवती महाभागा गायति। जय चन्द्रभ्राता। जयतु जिनेन्द्रः। मनसा सततं स्मरणीयं वचसा सततं वदनीयं लोकहितं मम करणीयं लोकहितं मम करणीयं गहनारण्ये घनान्धकारे बन्धुजनाय स्थिता गहरे तत्र मया सचरणीयं लोकहितं मम करणीयं मनसा सततं स्मरणीयं लोकहितं मम करणीयम्। शोभनं, बहु उत्तमं गीतवती भवती अपि। भवत्याः कृते धन्यवादाः। स्वागतं वयं कुर्मः। सर्वेषां पक्षतः अहम् इतः एव स्वागतं करोमि। पश्यन्तु, एवं वयं गीतं गास्यामः तर्हि संस्कृते वयं गतिं प्राप्स्यामः। एकस्मिन् दिने कथाश्रवणमपि अहम् अत्र स्थापयिष्यामि। इतोपि समयं किञ्चित् दास्यामि कक्षायाः कृते। अत्र कथास्थापनं कृत्वा भवतां समक्षं कथाश्रवणमपि कारयिष्यामि। अद्य किञ्चित् संवादं कृत्वा वयं कक्षां स्थगिष्यामः। पुनः स्वरूपसम्बोधन इति ग्रन्थस्य किञ्चित् पठनमपि करिष्यामः। अस्तु, निवेदनं करोमि अहम्। संवादं कः करिष्यति, का वा करिष्यति? संस्कृते 5 वाक्यानि वक्तव्यानि केवलम्, अधिकं नास्ति। हम कोशिश करें। आम्, करोतु। कः अस्ति? अनीता। अनीता महोदय, भवती पूर्वम् उक्तवती वा? न। अस्तु, अद्य अहम् एकं विषयं वदामि। तस्मिन् विषये भवती स्वकीयविचारान् वदतु। तथा कुर्मः। सरलं विषयः वर्तते भारतम्। भारतदेशे वयं निवसामः। भारतम् इति विषये भवती किं किं जानाति? संस्कृतेन वदतु। भारत वाक्यं कठिनं भवति चेत् हिन्दी मध्ये वदतु, चिन्ता नास्ति। वयं तत् साहाय्यं करिष्यामः। भारत देश एक लोकतंत्र राज्य है, जो लोकतंत्र राष्ट्र है। भारतं लोकतान्त्रिकं राज्यम् अस्ति। भारत देश में धार्मिक स्वतंत्रता है। अहम् इतः प्रश्नं करोमि, भवती उत्तरं वदतु। साक्षात् तत् वाक्यनिर्माणे कदाचित् काठिन्यं भवति। प्रश्नं करोमि अहं। महोदये, जयतु जिनेन्द्रः।
जयतु जिनेन्द्र भ्राता। आम् अद्य वयं भारतविषये किञ्चित् जानीमः। वदतु अस्माकं देशस्य नाम किम्? अस्माकं देशस्य नाम भारतः। भारतम् इति अस्ति। भारतम्। भारतदेशस्य राजधानं कुत्र अस्ति? भारतदेशे राजधानं देहली नाम्नि नगरे आसीत् अस्ति। अस्ति। नवदेहली भारतस्य राजधानम् अथवा भारतदेशस्य राजधानं नवदेहली अस्ति। अस्ति। भारतदेशस्य प्रधानमन्त्री कः अस्ति? भारतदेशे प्रधानमन्त्री श्री नरेन्द्र मोदी अस्ति। भारतदेशस्य उत्तरदिशायां कः पर्वतः? भारतदेशे उत्तरदिशः हिमालयः पर्वतः अस्ति। कृपया वाक्यं ध्यानेन शृणोतु। अहं पृच्छामि भारतदेशस्य उत्तरदिशायां कः पर्वतः? तर्हि उत्तरं तथैव वक्तव्यं। भारतदेशस्य उत्तरदिशायां हिमालयपर्वतः अस्ति। भारतदेशस्य दक्षिणदिशायां कः देशः अस्ति? भारतदेशे दक्षिण दिशायां एकः आसाम। न, आसाम दक्षिणदिशायां देशः अस्ति। न श्रीलंका। जानामि। श्रीलंका। श्रीलंका इति एकः लघु देशः अस्ति। तत्र एव अस्माकं भगवान् राम गतवान् इति जनश्रुतिः अस्ति। अस्तु, इदानीं भवत्याः कृते बहवः धन्यवादाः। भवती सम्यक् रीत्या भाई साहब, मैं उत्तरं। पूछना चाह रही हूँ भाई साहब, राजधानी बोलेंगे कि राजधानम? अहं तत्र संस्कृतशास्त्रेषु राजधानम् इति पठितवान्। हाँ, वर्तमानकाले मुझे राजधानी वही इति सुनाई चलति। आया, तो मैंने नास्ति कहा मैंने चिन्ता, गलत तो नहीं सुना। अनेके शब्दाः जी। त्रिषु लिङ्गेषु चलन्ति। पश्यन्तु, अनेके शब्दाः भवन्ति ये त्रिषु लिङ्गेषु भवन्ति। केचन शब्दाः अच्छा। नियतलिङ्गाः। सुनिए, आज आपको एक सिद्धांत बताते हैं संस्कृत का। बात आ गई है। संस्कृत शास्त्रे शब्दाः द्विविधाः, नियतलिङ्गाः अनियतलिङ्गाः च। नियतलिङ्गाः अर्थात् येषां लिङ्गं नियतम् अस्ति, तस्मिन्नेव लिङ्गे ते चलिष्यन्ति, तेषां रूपाणि। पुनः अनियतलिङ्गाः अर्थात् ये कस्मिन्नपि लिङ्गे भवितुं शक्नुवन्ति, तथा अपि भवन्ति। अतः राजधानं जी भाई साहब, जी, प्रणाम करते हैं। विशेषणशब्दाः यथा भवन्ति ते अनियतलिङ्गाः भवन्ति। यथा सुन्दरः, सुन्दरी, सुन्दरं, सुन्दरं वस्तु, सुन्दरी बालिका, सुन्दरः जनः, सर्वत्र रूपाणि चलन्ति। अतः अनेके शब्दाः अनियतलिङ्गाः, केचन तु नियतलिङ्गाः भवन्ति। अस्तु, अद्य एतावत्पर्यन्तं वयम् अस्यां कक्षायां पठामः। सर्वेषामपि स्वागतं। भवन्तः सम्यक् रीत्या पठन्ति। बहवः धन्यवादाः। जयतु भैया जी, जिनेन्द्र। गृह कार्य कुछ गृहकार्यं किम् अस्ति? अद्य अपि 10 वाक्यानि संस्कृतभाषायां वक्तव्यानि। अस्तु, तदेव गृहकार्यम्। ऑडियो डालना है। आम्, ऑडियो एव। यतोहि अनेकेषां जनानां पार्श्वे पुस्तकं प्रायः गतम् अथवा आगमिष्यन्ति। अतः इदानीं लिखित अभ्यासम् अहं न वदामि, भाषणं कुर्वन्तु। भैया जी, ये भूतकाल का या कोई भी? किमपि अथवा भूतकाले एव वदतु। भूतकाले वदतु। भूतकालस्य वाक्यानि वदन्तु। 10 वाक्यानि उक्त्वा तत्र रिकॉर्डिंग कृत्वा प्रेषयन्तु। भैया जी, जब हाँ। तक पुस्तकें नहीं आती तब तक कल का अभ्यास आज नहीं दे सकते आप? हाँ। कल जो देना है हमें एक वो आज लिख सकते हैं ना? उत्तमः विचारः अस्ति। मनीषा महोदय, भवत्याः पार्श्वे पुस्तकम् अस्ति? आम्, अस्ति। भवती वदति तत् कृपया श्वस्तन अभ्यासत्रयं कृपया तत्र प्रेषयतु। तत्र चित्रं स्वीकृत्य अथवा PDF मध्ये स्क्रीन्शॉट स्वीकृत्य तत्र पत्रत्रयं महोदयाय ग्रुप मध्ये, समूह मध्ये प्रेषयतु। ठीक है, आगे के 3-4 पेज आप भेज दीजिए ताकि जिनके पास पुस्तक नहीं है वो लिख लेंगे। जी जी भैया जी, आज की रिकॉर्डिंग भेज दीजिए और
क्लास अटेंड नहीं कर पाए। अस्तु, अहं प्रेषयामि।